वन्दे वन्दारु मन्दार इन्दिरानन्दकन्दलम् अमन्दानन्दसन्दोहं बन्धुरं सिन्दुराननम् अङ्गं हरे पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिल विभूतिदपाङ्गलीला माङ्गल्यदात् मम मङ्गल देवतायाः मालादृशोर्मकरीव महोत्पलेया समे श्रियं धिषतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षा मानन्दकेतुरधिकं मुरिविश्वशोऽपि ईशन्निषीदमयि मीक्षणार्थं मिन्दीवरोदर सहोदर मिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दाम् मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपद्मनेत्रम् भूते भवन्मम भुजनाङ्गशयनाङ्गनायः कालाम्बुदालिललितोरतिकैटभारे धारातरे स्फुरितय तटितङ्गनेव मातः समस्तजगतां महनीयमूर्तिं भद्राणि मे दिशतु भार्गव नन्दनायाः वाक्वन्तरे मुरुजितः त्रियकौस्तुभेया हारावली हरिनीलय मयि विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमवहेतु मे कमलालयायाः प्राप्तं पदं प्रमतः खलु यत्प्रभावात् माङ्गल्यवादि मधुमन्दने मन्मदेन मय्यापते तदिह मर्दनमीनाक्षिनाथम् मन्दालसाञ्च मकरालय कन्यकायाः उद्याधयानुपवनो द्रविणाम्बुदारा मास्मिन्न किञ्चन विहङ्गशिशौ विषण्डे दुष्कर्म कर्ममपनीय चिराय दूरम् नारायण प्रणयिनि नयनाम्बुवाः दृष्टि प्रभुष्ट कमलोदर दीप्तिरिष्टाम् पुष्टिं कृषिष्ट मम पुष्कर विस्तरायाः गीर्देवती गरुडध्वज सुन्दरीति शाकाम्बरीति शशिशेखर वल्लभेति सृष्टिस्थिति प्रलय कीलिक संस्थिताया तस्मै नमः त्रिभुवनैक गुरोतरुण्यै शुद्ध्यै नमोऽस्तु शुभकर्म फलप्रसूत्यै रत्यै नमोऽस्तु रमणीय गुणार्णवायै ऋत्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्यै नमोऽस्तु पुरुषोत्तम वल्लभायै नमोऽस्तु नालिका निभाननायै नमोऽस्तु दुःखोदति जन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायण वल्लभायै
नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु शाखायुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरसिस्थितायै नमोऽस्तु लक्ष्मीकमलाययायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दनात्मज वल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षी तद्वन्दनानि दुरिता हरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासना विधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसै त्वां मुरारी हृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमों शुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूति करिप्रसीद मह्यम् प्रातर्नमामि जगतां जननीमशेषलोकादिनादगृहिणीं मामृताभिपुत्रीम् कमले कमलाक्षवल्लभे त्वं करुणापुरतरङ्गिते रौपाङ्गै अवलोकय मामकिञ्चनानां प्रथमं पात्रमाकृतिमं दयाया अवलोकय मामकिञ्चनानां प्रथमं पात्रमाकृतिमं दयाया बिल्वाटने मच्चिलतसरोजे सहस्रपत्रे सुखसन्निविष्टाम् अष्टापदाम्बोरुहपाणिपद्मां सुवर्णवर्णां प्रणमामि लक्ष्मीं कमलासनापाणिना ललाटे लिखितामक्षरपङ्क्ति मध्यजन्तोः अम्बोरुहं जन्मगृहं भवत्याः वक्षस्थलम्बोगृहं मुरारेः कारुण्यतः कल्पय पद्मवासे लीलागृहमे हृदयारविन्दम् स्तुवन्ति ये स्तुतिः रमाभिरङ्गहम् त्रयीमयीं त्रिभुवनमातरम् रमां गुणादिका गुरुतरभाग्यभागिनो भवन्ति ते बुधभविताशयाः कनकदारास्तवं यत्शङ्कराचार्यनिर्मितं त्रिसन्ध्यं यः पठे नित्यं स कुबेर समो भवेत्।